अथ श्रीगणेशस्तवराजस्तोत्रम्। अस्य श्रीगणेशस्तवराजमन्त्रस्य भगवान् सदाशिवऋषिः अनुष्टुप् छन्दः। श्रीमहागणपतिर्देवता। श्रीमहागणपतिप्रीत्यर्थे जपे विनियोगः। विनायकैकभावना समरचना समर्पितं प्रमोदकैः प्रमोदकैः प्रमोदमोदमोदकम्। यदर्पितं सदर्पितं न वान्नधान्यनिर्मितं न खण्डितं न खण्डितं न खण्डमण्डनं कृतं। सजातिकृद्विजातिकृत् स्वनिष्ठभेदवर्जितं निरञ्जनं च निर्गुणं निराकृतिः निष्क्रियम्। सदात्मकं चिदात्मकं सुखात्मकं परं पदं भजामि तं गजाननं स्वमाययात्तविग्रहम्। गणाधिपत्वमष्टमूर्तिरीशसु नरेश्वरस्त्वमम्बरं च शम्बरं धनञ्जयः प्रभञ्जनः। त्वमेव दीक्षितः क्षितिर्निशाकरः प्रभाकरश्चराचरप्रचारहेतुरन्तराय शान्तिकृत्। अनेकदन्तमालनीलमेकदन्तसुन्दरं गजाननं नमो गजाननामृताब्धिचिन्दिरम्। समस्तवेदवादसत्कलाकलापमन्दिरं महान्तराय कृत्तमूर्खमाश्रितोन्दुरुं परम्। सरत्नहेमघण्टिका निनादनूपरस्वनैर्मृदङ्गतालनादभेदसाधनानुरूपतः। धिमिद्धिमित्तथोङ्गथोङ्ग थय्य थय्य शब्दतो विनायकः शशाङ्कशेखरः प्रहृष्य नृत्यति। सदा नमामि नायकैकनायकं विनायकं कलाकलापकल्पनानिनादमादिपूरुषम्। गणेश्वरं गुणेश्वरं महेश्वरात्मसम्भवं स्वपादपद्मसेविनामपारवैभवप्रदम्। भजे प्रचण्डतुन्दिलं सदन्दशूकभूषणं सनन्दनादिवन्दितं समस्तसिद्धसेवितम्। सुरासुरौघयोस्तदा जयप्रदं भयप्रदं समस्तविघ्नघातिनं स्वभक्तपक्षपातिनं। कराम्बुजाक्तकङ्कणः पदाब्जकिङ्किणीगणो गणेश्वरो गुणार्णवः फणीश्वराङ्गभूषणः। जगत्त्रयान्तराय शान्तिकारकोऽस्तु तारको भवार्णवस्थघोरदुर्गः चिदेकविग्रहः। यो भक्तिः प्रवणश्चराचरगुरोस्तोत्रं गणेशाष्टकं। शुद्धः संयतचेतसा यदि पठेन्नित्यं त्रिसन्ध्यः पुमान्। तस्य श्रीरतुला स्वसिद्धिसहिता श्रीशारदा सर्वदा। स्यातां तत्परिचारके किल तदा काः कामनानां कथाः। इति श्रीरुद्रयामले गणेशस्तवराजस्तोत्रम्।